रथकारेभ्यश्च वो नमः। नमो निषादिभ्य पुञ्जष्टिभ्यश्च वो नमः। नमो शनिभ्य मृगयाभ्यश्च वो नमः। नमः सभ्यसपतिभ्यश्च वो नमो। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सतिकण्ठाय च नमो कपर्दिने च विप्ततेशाय च नमो सहस्राख्याय च सुदधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो विलुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्ष्यसे च नमो वृद्धाय च सवृधे च नमो ग्रीवधाय च प्रपथाय च नमः आसवे चाजिराय च नमः शीघ्राय च शिव्याय च नमो उर्म्याय च वसन्याय च नमो नादयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो ॐ नमः शिवाय च घन्याय च रुद्र्याय च नमो सव्याय च परिसर्याय च नमो यज्ञाय च क्षम्याय च नमो सुलज्जाय च वसन्याय च नमो रुवाय च खलवाय च नमो वन्याय च कक्षाय च नमो श्रवाय च प्रतिश्रवाय च नमो आसुसेनाय च आसुरथाय च नमो असुराय च भवेदिने च नमो विलिमिने च कविचिने च नमो वर्मिणे च वरुधिने च नमो श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्टमे च प्रभ्रसाय च नमो निसङ्गिणे ईसुदेवते च नमस्ते नमो नमः नमः तीक्ष्णसणे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रद्धाय च पत्याय च नमो काट्याय च नित्याय च नमो कुल्याय च सरस्याय च नमो नादयाय च वैसन्ताय च नमो कुप्याय च भट्याय च नमो नित्याय च पत्याय च नमो विद्याय च विद्युताय च नमो वर्षाय च वर्षाय च नमो वात्याय च निस्माय च नमो वाक्तव्याय च वास्तपाय च नमः सोमाय च रुद्राय च नमः स्तम्राय च अरुणाय च नमः संगवे च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रीवधाय च दुर्वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तराय नमः संभवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो भार्याय च भार्याय च नमः पुत्रणाय च स्तृणाय च नमः तीर्थाय च कुल्याय च नमः सस्याय च फन्याय च नमः शिखत्याय च प्रभय्याय च नमः किंशिलाय च क्षणाय च नमः कपर्दिने।